देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे। ॐ देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे।
ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे
ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ॐ देवेन्द्राणि नमोस्तोभ्यं देवेन्द्रप्रियभामिनि विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे
ओम देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे ओम देवेन्द्राणी नमोस्तोभ्यं देवेन्द्र प्रिय भामिनी विवाहं भाग्यमारोग्यं शीघ्रं चेदेहि मे।